गौरीशं देवं मृत्युञ्जयेश्वरं मृतसञ्जीवनं नाम्ना कवचं प्रजपेत् सदा सारात्सारतरं पुण्यं गुह्याद्गुह्यतरं शुभं महादेवस्य कवचं मृतसञ्जीवनामकं समाहितमना भूत्वा शृणुष्व कवचं शुभं श्रुत्वैतद्दिव्यकवचं रहस्यं कुरु सर्वदा वराभयकरो यज्वा सर्वदेवनिषेवितः मृत्युञ्जयो महादेवः प्राच्यां मां पातु सर्वदा दधानः शक्तिमभयाम् त्रिमुखं षड्भुजः प्रभुः सदाशिवोऽग्निरूपी मामाग्नेयां पातु सर्वदा अष्टादशभुजोपेतो दण्डाभयकरो विभुः यमरूपी महादेवो दक्षिणस्यां सदावतु खड्गाभयकरो धीरो रक्षो गणनिषेवितः रक्षोरूपीमहेशो मां नैऋत्यां सर्वदावतु सर्व रत्नाकरनिषेवितः वरुणात्मा महादेवः पश्चिमे मां सदावतु गदाभयकरः प्राण नायकः सर्वदा गतिः वायव्यां मारुतात्मां शङ्करः पातु सर्वदा शङ्खाभयकरस्थो मां नायकः परमेश्वरः सर्वात्मान्तरदिग्भागे पातु मां शङ्करः प्रभुः सुलाभयकरः सर्वविद्यानामधिनायकः ईशानात्मा तदै सैन्यं पातु मां परमेश्वरः ऊर्ध्वभागे ब्रह्मरूपी विस्वात्माधः सधावतुः शिरोमे शङ्करः पातु ललाटं चन्द्रशेखरः भ्रूमद्यं सर्वलोके सस्त्रिनेत्रो लोचनेऽवतु भ्रूयुग्मं गिरिसः पातु कर्णौ पातु महेश्वरः नासिकां मे महादेव ओष्ठौ पातु वृषध्वजः जिह्वां मे दक्षिणामूर्तिर्दन्तान् गिरिसोवतु जेयो मुखं पातु कण्ठं मे नागभूषणः पिनाकिमत्करौ पातु त्रिशूलिहृदयं मम पञ्चवक्त्रः स्तनौ पातु उदरं जगदीश्वरः नाभिं पातु विरूपाक्षः पार्श्वौ मे पार्वतीपतिः कटदव गिरीशो मे पातु पा प्रमदिप गुह्य महेशर पातु ममो रूपातु भैरवः भैरव जानु मे जगद्धर्ता जंघे मे जगदंबिका पाद मे सतत पा गिरिशः पातु मे भार्यां भवः पातु मम मृत्युञ्जयो ममायुष्यं चित्तं मे गणनायकः सर्वाङ्गं मे सदा पातु कालकालः शिवः ये तत्ते कवचं पुण्यं देवतानां च दुर्लभं मृतसञ्जीवनं नाम्ना महादेवेन कीर्तितं सहस्रावर्तनं चास्य पुरश्चरणमीरितं यः पठेच्छृणुयान्नित्यं समाहितः सकालमृत्युं निर्जित्य सदायुष्यं समश्नुते हस्तेन वा यदा स्पृष्ट्वामृतं सञ्जीवयत्यसौ आधयो व्याधयस्तस्य न भवन्ति कदाचन कालमृत्युमपि प्राप्तमसौ जयति सर्वदा अणिमादिगुणैश्वर्यं लभते मानवोत्तमः युद्धारम्भे पठित्वेदम् अष्टाविंशतिवाकरम् युद्धमध्ये स्थितः शत्रुः सद्यः सर्वैर्न दृश्यते न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै विजयं लभते देव युद्धमध्येपि सर्वदा प्रातरुद्धाय सततं यः पठेत् कवचं शुभम् अक्षयं लभते सौख्यम् इह लोके परत्र च सर्वव्याधिविनिर्मुक्तः सर्वरोगविवर्जितः अजरामरणो भूत्वा सदा षोडशवार्षिकः विचरत्यखिलान् लोकान् प्राप्य भोगांश्च दुर्लभान् तस्मादिदं महागोप्यं कवचं समुदाहृतं मृतसञ्जीवनं नाम्ना देवतैरपि दुर्लभम् इति वसिष्ठकृतमृतसञ्जीवनकवचस्तोत्रम्